ஸ்ரீ குருப்யோ நமஹ. ஸ்ரீ துர்வாச முனி விரச்சிதம் ஸ்ரீ ஸ்வயம்வரா பார்வதி மந்திரமாலா ஸ்தோத்திரம். ध्यानं शम्भुं जगन्मोहनरूपपूर्णं विलोक्य लज्जाकुलितां स्मिताढ्यां मधुकमालां स्वसखीकराभ्यां सम्बिभ्रते मद्रिसुतां भजेयं। स्वयंवरा ध्यानं। हेमाभामतिवागतीतगुणशीलान्तामशिल्पाकृतिं प्रेमारोहमनोहरां करलसत्कल्याणदामान्वितां श्यामामीश्वरमुद्यतां वरयितुं त्रैलोक्यसम्मोहिनीं कामापादनकल्पवल्लिमणिशं वन्दे परां देवतां बालार्कायुतसुप्रभां करतले रोलम्बमालाकुलां मालां सन्ददतीं मनोहरतनुं मन्दस्मितोद्यन्मुखीं मन्दं मन्दमुपेयुषीं वरयितुं शम्भुं जगन्मोहिनीं वन्दे देवमुनीन्द्रवन्दितपदाम् इष्टार्थदां पार्वतीं करधृतवर्णमाल्या सर्वरत्नाङ्गभूषा निखिलनयनचेतोहारिरूपाग्र्यवेषा भवतु भवदभीष्टप्राप्तये शैलकन्या पुरुषयुवतिवश्या कृष्टिनित्यप्रहर्षा। अत श्री स्वयंवरा पार्वती मन्त्रमाला स्तोत्रम्। बन्दूकवर्णाम् अरुणां सुगात्रां शम्भुं समुद्दिश्य शनैरुपेताम् अम्बोजमृद्वीमभिलाषदात्रीं सम्भावये निर्जरदारुकल्पां ह्रीमन्तराणि चरणाग्रगतिप्रपातेष्वामञ्जुसङ्क्वणित कङ्कणकिङ्किणीनि कामं कुमारी तव तानि शिवे स्मरामि क्षेमङ्कराणि जनकालय केलनानि योगेन बाल्यवयसो ललितां पुरस्ताद् द्रागेव कण्ठविलसत्कनकूर्मिकौगाम् आकम्रनद्दर्शनां भवतीं निरीक्षे श्रीकण्ठभामिनी कदा प्रपदीनवेणी। गिर्यल्पमुग्धविशदं नवयौवनं श्रीदुर्यं विलासमयमक्ष्णिकृशं विलग्ने पर्युच्छ्रितं कुचभरे जगणे गणं यत् पर्युत्सुकोऽस्मि सततं जननि प्रसीद। निर्दूतकुण्डलमुदञ्चितघर्मलेशं विस्रस्तकेशमभितश्चलदीक्षणान्तं निर्ध्वाणिकङ्कणमुदग्रकुचान्तमन्तः बध्नामि तातगृहकन्दुककेलनन्ते योगेश्वरं प्रचुरभक्तिगिरीशमारात् एकान्तवर्तिनमुपेत्य तपश्चरन्तम् आकाङ्क्षया परिचरिष्णुमनाकुलां त्वां ये केचिदीश्वरि भजन्ति त एव धन्याः। गिर्यात्मजे मदनदाह महावमान पर्याकुला पुरहरे हृदयं निधाय कुर्यास्तपो विदधति कुशलानि भूभृत् पर्यायपीनकुचकुम्भ विशुम्भदङ्गी निध्यायमान सदृशा मुकुरिन्दुचूडं मध्ये स्थिता रहसि पञ्चहुताशनानां तत्तादृशेन तपसा जगदण्डबाजां वित्रा सदा त्रिपरिपाहि सदाशिवेनः योग्यं वटोर्वपुरुपस्थितमात्मभक्तिं दीर्घां परीक्षितुमनुक्षणमाक्षिपन्तम् साक्षात् गिरीशमवधूय रुषा प्रयाते द्राक्तेन संश्रितपदां भवतीं भजामः। गेहे निजे वर्णदामलसत्कराब्जां व्याहारिनूपुरमुदञ्चितमन्दहासां नीहारबाणुधरमुच्चलितां वरीतुं मोहावहां त्रिभुवनस्य भजामहे त्वां। श्वस्ता हि कङ्कणविलोकनभीतभीतं प्रत्यग्ररागविवशं मम तं निदेहि उत्स्वेदवेपथुपिनाकभृता गृहीतं रुद्राणि दक्षिणकराम्बुजमुत्। सप्तमाङ्गे रिष्टापहं भवतु भर्तृणकेन्दुबिम्बस्पष्टानुबिम्बिततनुं विबुधापगां तां दृष्ट्वाशुरागरभसोदय शोणकोणं दृष्टिद्वयं तव करग्रहणे स्थितं नख योगेन वे तव भवानि शिवानि दद्यात् द्रागेव सत्वरमपत्रपया निवृत्तं सा कम्पमालिवचनैर्विहिताभिमुख्यं द्रागुत्स्मितं पुरभिदा परिरब्धमङ्गं गत्यानितं बबरमन्तरया सलज्जैः अर्धेक्षणैरसकलाक्षरवाग्विलासैः हृद्यैष विभ्रमगुणैर्मदनारिधैर्य प्रस्तारहारिणि शिवे जननि प्रसीद भद्रामुखेन्दुनमनादभिवीक्षणेषु प्रत्युक्तिदानविरमानवसत्कथासु उद्वेपनादपि हठात् परिरम्भणेषु पत्युः प्रमोदजननी जननि प्रसीद यं नाथमादिमुनयो निगमोक्तिगुम्बेष्वालक्ष्यतान्तमनसो विमुखी भवन्ति सन्नह्यतेन दयितेन मनोज विद्यानन्दानुभूतिरसिके जननि प्रसीद कल्याणकुन्तलभरं नवकल्पवल्ली पुष्पोल्लसद्बहुलसौरभ लोभनीयं कल्याणधाम शशिखण्डमखण्डशोभा कल्लोलितं तव महेश्वरि संश्रयामः रिञ्चोलिका तव शिवे निटिलालकानां न्यञ्चत्पटीरतिलके निटिले विभान्ति मञ्जुप्रसन्नमुखपद्मविहारि लक्ष्मी पिञ्चातपत्ररुचिरा हृदि नः समिन्दां सम्यग् ब्रुवौ तव विलासभुवौ स्मरामः सम्मुग्धमन्मथशरासनचारुरूपे हृन्मध्यगूढनिहितं हरधैर्यलक्ष्यं यन्मूलयन्त्रितकटाक्षशरैर्विभिन्नं कम्रासितासितरुचा श्रवणान्तदीर्घाः बिम्बोकडम्बरभृतो निभृतानुकम्पाः सम्पातु कामयि भवन्तु पिनाकिवक्त्र बिम्बाबुजन्म मधुपासति ते कटाक्षाः लग्नाभिराममृगणाभिविचित्रपत्रं मग्नं प्रभासमुदये तव गण्डबिम्बं चित्ते विभातु सततं मणिकुण्डलोद्यत् रत्नानुबिम्बपरिचुम्बितमम्बिकेनः स्थानो सदा भगवतः प्रियता निदानं प्राणादपि प्रविरलस्मितलोभनीयं स्थानीकुरुष्व गिरिजे तव बन्धुजीव श्रेणी सगन्धमदरं दिशणान्तरेणः वन्दामहे कनकमङ्गलसूत्रशोभा सन्दीप्तकुङ्कुमवलित्रयभङ्गिरम्यं मन्द्रादिकस्वरविकस्वरनादविद्या सन्दर्भगर्भमगजे तव कण्ठनालं रक्षार्थमत्र मम मूर्धनि दत्स्व नित्यं दक्षारिगाढपरिरम्भरसानुकूलम् अक्षामहेमकटकाङ्गदरत्नशोभं लाक्षाविलं जननि पाणियुगं त्वदीयं जम्बारिकुम्भिवरकुम्भनिभामुरोज कुम्भद्वयीं ललितसंभृतरत्नमालां शम्भोर्भुजैरनुदिनं निबिडाङ्कपाली सम्भावितां भुवनसुन्दरि भावयामः गर्वापहे वटदलस्य तनूदरान्ते निर्व्यूढभासितवनाभिसरस्य गादे शर्वावलोकरुचिमेदुररोमवल्ली निर्वासिते वसतु मे दिशणामराली मच्चेतसि स्फुरतु माररथाङ्गभङ्गीम् उच्चैर्ददानमतिपीवरतानिदानम् स्वच्छन्दरत्नरशना कलितान्तरीय प्रच्छन्नमम्ब तव कम्रनितम्बबिम्बम् स्यन्दानुरागमदवारि पुरारि चेतः सन्नागबन्धमणिवेणुकमूरुकाण्डम् बन्दीकृतेन्द्रगजपुष्करमुग्धरम्भं। नन्दामसुन्दरी शिवे हृदि सन्ददानाः मुग्धोल्लसत्कनकनूपुरनग्धनाना रत्नाभयोर्ध्वगतया परितोऽभिरामम् चित्तप्रसूतिजयकाहलकान्तिजङ्गा युग्मं त्वदीयमगनन्दिनि चिन्तयामः। खट्वाङ्गपाणिमकुटेन तदा तदा संगृष्टाग्रयोः प्रणतिषु प्रणयप्रकोपे अष्टाङ्गपातसहितं प्रणतोऽस्मि लब्धुम् इष्टां गतिं जननि पादपयोजयोस्ते। हृद्यर्पणं मम मृजन्तु तदा त्वदङ्गम् उद्यद्रविद्युति भवेदिह सानुबिम्बम् उत्तुङ्गदैत्यसुरमौलिभिरुह्यमाणा रुद्रप्रिये तव पदाब्जभवाः परागाः दद्यासुकानि मम चक्रकलान्तरस्था रक्ताम्बराभरण माल्यधरा जपाबा रुद्राणि पाशसृणि चाप शराग्रहस्ता कस्तूरिकातिलकिनी नवकुङ्कुमार्दा यत्पङ्कजन्मनिलयं करपद्मशुम्भत् अम्बोरुहं भुवनमङ्गलमाद्रियन्ते अम्बोरुहाक्षसुकृतोत्करपाकमेकं सम्भावये हृदि शिवे तव शक्तिभेदम्। मन्दारकुन्दसुषमाकरपल्लवोद्यत् पुण्याक्षदामवरपुस्तकपूर्णकुम्भा चन्द्रार्धचारुमकुटा नवपद्मसंस्था सन्धे दिवि तु भवती हृदि नस्त्रिनेत्रा मध्ये कदम्बवनमास्थितरत्नडोलाम् उद्यन्नखाग्रमुखरीकृत रत्नवीणा अत्यन्तनीलकमणीयकलेवरां त्वाम् उत्सङ्गलालितमनोज्ञशुकीम् उपासे वर्तामहे मनसि सन्ददतीं नितान्त रक्ताम्बराभयविराजिकरारविन्दाम् उद्वेलमध्यवसतिं मधुराङ्गि मायां तत्त्वात्मिकां भगवतीं भवतीं भजन्तः शम्भुप्रियां शशिकला कलितावतंसां सम्भाविता भयवरां कुशपाशपाणिं सम्पत्प्रदाननिरतां भुवनेश्वरीं त्वां शुम्भज्जपारुचमपार कृपामुपासे आरूढतुङ्गतुरगां मृदुबाहुवल्लीम् आरूढपाशश्रीनिवेत्रलतां त्रिनेत्राम् आरोपितामखिलसन्वणने प्रगल्भाम् आराधयामि भवतीं मनसा मनोज्ञां कर्मात्मिके जय जयाखिलधर्ममूर्ते चिन्मात्रिके जय जय त्रिगुणस्वरूपे कल्माषघर्मपिशुनान् करुणामृताद्रैः सम्मार्ज्य सम्यगभिषिञ्च दृगञ्चलैर्नः षण्णामसि त्वमधिदैवतमक्षराणां वर्णत्रयोदितमनुप्रकृतिस्त्वमेव त्वन्नाम विश्वमनुशक्तिकलं त्वदन्यत् किन्नाम दैवतमिहास्ति समस्तमूर्ते या कापि विश्वजनमोहन दिव्यमाया श्रीकामवैरिवपुरर्धहरानुभावा प्राकाश्यते जगदधीश्वरि सा त्वमस्मान् मूकाननन्यशरणान् परिपाहि दीनान् कर्त्रे नमोऽस्तु जगतो निखिलस्य भर्त्रे हर्त्रे नमोऽस्तु विधि विष्णु हरात्मशक्त्यै भुक्त्यै नमोऽस्तु भुवनाभिमतप्रसूत्यै मुक्त्यै नमोऽस्तु मुनिमण्डल दृश्यमूर्त्यै षड्वक्त्रहस्तिमुखजुष्टपदस्य भर्तुः इष्टोपगूहनसुधाप्लुतमानसस्य दृष्ट्या निपीय वदनेन्दुमदक्षिणाङ्के तुष्ट्या स्थिते वितरदेवि दयावलोकान् यत्नान्तरं भवितृभूतभवं मया यत् स्वप्नप्रजागरसुषुप्ति। मूर्तिषु वाङ्मनोऽङ्गैः नित्यं त्वदर्चनकलासु समस्तमेतत् भक्तानुकम्पिनि ममास्तु तव प्रसादात्। स्वाहेति सागरसुतेति सुरापगेति व्याहाररूपसुषमेति हरिप्रियेति नीहारशैलतनयेति पृथक् प्रकाश रूपां परेश महिषीं भवतीं भजामः। हारस्फुरत्कुचगिरे हरजीवनाथे हारिस्वरूपिणि हरिप्रमुखाभिवन्द्ये हेरम्बशक्तिधरनन्दिनि हेमवर्णे हे चण्डी हैमवती देवी नमो नमस्ते। ये तु स्वयंवरमहास्तव मन्त्रमेतं प्रातर्नरा सकलसिद्धिकरं जपन्ति भूतिप्रभावजनरञ्जनकीर्तिसौन्दर्यारोग्यमायुरपि दीर्घममी लभन्ते। शतक्रतुप्रभृत्यमत्यतत्यभिप्रणत्युपक्रम प्रसृत्वरस्मितप्रभाञ्चितास्य पङ्कजे हरप्रिये वरप्रदे धराधरेन्द्रकन्यकि हरिद्रया समन्विते दरिद्रतां हरद्रुतं। शतक्रतुप्रभृत्यमर्त्यतत्यभिप्रणत्युपक्रम प्रसृत्वरस्मितप्रभाञ्चितास्य पङ्कजे हरप्रिये वरप्रदे धराधरेन्द्रकन्यकि हरिद्रया समन्विते दरिद्रतां हरद्रुतम्। इति श्री स्वयंवरा पार्वती मन्त्रमाला स्तोत्रं सम्पूर्णं। श्री गुरुभ्यो नमः।